प्रारम्भं करोतु भगिनि। अहं शक्नोमि वा? हाँ, मैथिली भगिनी करोतु। ट्रै करोमि। या कुन्देन्दुदुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभुदिभिर्देवैः सदा वन्दिता सा मा बाधु सरस्वती भगवती निःशेषजाड्यावः। शुक्लां ब्रह्मविचारसार परमा आद्यां जगद्व्यापिनी वीणा पुस्तकधारिणीमभयदां जाड्यान्तकारां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरी भगवतीं बुद्धिप्रदां शारदां बुद्धिप्रदां शारदाम् येनाक्षरसमाम्नाय अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनीं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ओम श्री गुरुभ्यो नमः। हरिः ओम। सर्वेभ्यः नमो नमः। धन्यवादः भगिनी। गतवर्गे वयं लङ्लकारस्य प्रत्ययादेशः दृष्टवन्तः। सर्वे जानन्ति वा? मनसि सन्ति सर्वेषाम्? आं महोदय। आदौ लङ्लकारस्य प्रत्ययः वदन्तु सर्वे। लङ्लकारस्य परस्मैपदी प्रत्ययः लङ्लकारस्य। सत्या भगिनी? आं महोदय। लङ्लकारस्य परस्मैपदी प्रत्ययः परस्मैपदी प्रत्यय ताताम् अन् स तं त अं व म। आत्मनेपदी अपि वदामि वा महोदय? आत्मनेपदी कार्तिकेय महोदय वदति। महोदय अहं किञ्चित् अध्ययनं ट्रावेल् मध्ये अस्ति। अस्तु, मैथिली भगिनी वदतु। I will try Mahodaya because I keep forgetting. Tam, itam, na. This is Lang Lakare. Can I see and tell Mahodaya? Still not getting there. Te, ate, to itam. To itam. On to them. Ta, itam, anta, taha, itam, dvam, I, vahi, mahi. अत्र पश्यन्तु, लङ्लकारस्य प्रत्ययः उत्तम परस्मैपदीषु त ताम् अन् स तं त अं व म। आत्मनेपदीषु त इताम् अन्त आह इतां ध्वम् इ वहि महि। एते प्रत्ययः अदन्त अङ्गानाम् अस्ति खलु। अनदन्त अङ्गानां प्रत्ययः किञ्चित् भिद्यते। Yesterday also I studied. Morning gone. Again it has abundance. अस्तु, तर्हि मूलप्रत्ययः के सन्ति वदतु। मूलप्रत्ययः परस्मैपदी मूलप्रत्ययः मिनल भगिनी वदतु। देख के चलेगा ना सर? नहीं, आप कब तक देख के चलेगा बताइए। मूल प्रत्यय तो याद होना चाहिए। परस्मैपदी आत्मनेपदी त आताम ज आस आथाम ध इट वहिंग महिंग। इट वही महिंग। Only for महिंग वहीना दीर्घीकार नास्ति। वही महि। वही महि। अस्तु, इदानीं अहं प्रश्नं पृच्छामि। अत्र तिप् अस्ति, सि तथा अन्ति। एतस्य रूपं कथं सिद्ध्यति? अन्येभ्यः अवसरं दद्मः खलु। सुजाता गुजर महोदय।
टी सी अंति ये प्रत्यय है, उनका लंग लकार रूप कैसे होगा? टी का तो कैसे मतलब मुझे तो अभी तो बोला कि त ताम अन्न है, लेकिन हाँ कैसे है? सूत्र क्या है? ध्यान में नहीं। याद में नहीं है, करना चाहिए ना, 15 दिन हाँ का टाइम था। और कोई? टित आत्मनेपदं टेरे, नो? जैसे आप न टीत, महोदय आप ना सबसे ना पहले बोलिए Oh, टीत that आत्मने is पदानम केरे किस में आएगा? जो टीत लकार के, ये तो गीत लकार है। astu. अहं वदामि वा महोदय? वदतु सत्या भगिनी। लंग इति मूलप्रत्यय, तत्र इतश्च इति सूत्रेण ता इति भवति, and सी अस्ति, तत्र ससजुषोः रुः इति सूत्रेण नो नो सकारः। नो प्लीज डोंट जंप द गन। आदौ तो सी अस्ति, तस्य सकार भवति, सकार एव भवति, सकार एव भवति इदानीं। सकार एव भवति, इतश्च इति सूत्रेण सकारः एव भवति, and then ससजुषोरोः इति सूत्रेण अनन्तरं वेट, व्हाट डिड आई एक्सप्लेन लास्ट टाइम? इकारस्य ससजुषोरुः कदा लोपः कदा भवति। आगच्छति? ससजुषोरुः पदान्ते, यदि पदान्ते पदान्ते सकार अस्ति तदा आगच्छति। इदानीं तो पदान्त नास्ति खलु। यदा पदान्तः अस्ति तर्हि एव पदान्त यदा भवति, यदा वयं धातुना सह अयं प्रत्ययस्य योजनं कुर्मः, तर्हि एव पदस्य निर्माणं भवति खलु। यदा पदस्य निर्माणं भवति तर्हि वयम् अन्तिम सकारस्य रुत्व कृत्वा तस्य विसर्ग कुर्मः। इदानीं न कुर्मः। दैट इज द फाइनल रूप, बट नॉट नाउ। ओके, अस्तु महोदय। अन्तपि अन्ति अस्ति, तत्र जोन्त इति सूत्रेण इकारस्य इतश्च इति सूत्रेण लोपः भवति। अन्त अस्ति, जोन्त इति सूत्रेण जकारस्य स्थाने अन्त इति भवति। अन्त अधिकं संयोगान्तस्य लोपः इति सूत्रेण तकारस्य लोपः अपि भवति, अन् इति अवशिष्यते। अनन्तरं नेक्स्ट अपि वदामि वा महोदय? न, सो व्हेन यू आर सेइंग, अथवा यदा भवती वक्तुम् इच्छति अन्तः इतश्च अथवा संयोगान्तस्य लोपः संयोगे कदा आगच्छति? पदान्ते सति। पदान्ते सति संयोगान्तस्य लोपः भवति। यावत् पदस्य निर्माणं न भवति तावत् पर्यन्तं लोपः अपि न भवति। सो वी आर एट अ प्रत्यय stage. We have not used the padant, we have not reached the padanta stage. If you are adding this anta pratyaya to any anga, then it will be a padanta, and then you can remove the takara antim tasya padantasya lopah, you can remove it. संयोगान्तस्य लोपः इति सूत्रेण। परन्तु यावत् पर्यन्तं पदः न भवति, पदं न भवति, तावत् पर्यन्तं लोपो न कर्तुं शक्नुमः खलु। अस्तु अस्तु महोदय। अनन्तरं वदामि वा? न, अन्येभ्यः अवसरं दद्मः। रीटा भगिनी वक्तुम् इच्छति वा? किं वक्तुं? वस् मस् इत्ययोः कः आदेशः भवति? तस्य प्रत्ययः कथम् आगच्छति? वस् मस् यः, नहीं हम न जानामि। आपको लेफ्ट साइड में प्रत्यय है जो लंग लकार के हैं, ठीक है। ये लेफ्ट हैंड साइड में मैंने प्रत्यय रखा है कि जो भूल जाते हैं उसके लिए। तो व और म हुआ, वस मस से व म कैसे हुआ? सकार का लोप कौन से सूत्र से हुआ? नहीं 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 नहीं, वह नहीं है यहाँ पर, वह नहीं है। नहीं वह है, सकार का लोप होता है ना। ना ना, बुक देखना नहीं है, बुक नहीं देखना है। नहीं
सकार का लोप होता है ना। हाँ, लोप तो होता है, लेकिन कैसे, कौन सा सूत्र से लोप होता है? डित्सु, मुझे डित्सु, लकारेश लोटी, नित्यम, नित्यम डित, नित्यं गितः। हाँ हाँ, नित्यम डितः, हाँ, नित्यम डितः सकार का लोप होता है। हम्म तो वो उत्तम पुरुष के जो वस्मस् प्रत्यय के सकार को लोप करता है। हाँ, महोदय, ठीक है अत्र अपि अपदान्ते न लोपः भवति, न पदान्ते एव न भवति खलु? न अत्र तो पदान्ते नास्ति अत्र। ओ, इदानीं चत्वारः अविप्रत्ययः भवति इदानीं। आम् महोदय। हाँ, कौन? वदतु। अरे वाह, तस्, थस्, थ, मिप्। वदामि वा? न अन्य कोऽपि? न कुमुद् भगिनी वदति वा? तस्त न तामादि, न न न न न सुजाता भगिनी, अलम् अलम् एक अलम्। मिनिट, अहम् अन्म्यूट। अन्येभ्यः अवसरं दद्मः। और कोई? उषा जी, शकुंतला जी, प्राजक्ता जी, उर्मी जी, कोई भी? एनीवन? You're asking about the Uttama Purusha, Mahodaya? No. These are common. Tas, thas, tha, mip. 4 pratyayas together. Because Nityam Nitaha, according to that Sakara Adesha, नित्यं गितः we have done वस्मस् प्रत्ययोः सकार आदेशः भवति, सकारः लोपो भवति। तर्हि व तथा Ma. म इति अवशिष्यते। इदानीं तस् थस् थ मिप्। Tas tam tas tamipam tam tam ताम tam tam ta. त I अम् forgot. अम् तस्थस्थमिपां तान्तं तामः, तस्थस्थमिपां तान्तं तामः। This is the most easiest sutra, which I'm not. You have सर, to just tell what is there. डित्सु लकारेषु यानी क्या, मुझे नहीं समझ। क्या चीज? डित्सु लकारेषु आपने दिखाया ना, तत् थस् थ मिप्, डित्सु लकारेषु सर्वेषु। एक मिनट, मैंने कहाँ पर आपको कहाँ पढ़ा पढ़े? तस्थाप्यान्तान्ताम् 34101। हाँ, तो ये भी लंग लकारी तो कर रहे हैं ना। ना ना, इसमें लिखा है ना तस्थस्थ मिप् डिष्टु लकारेषु, मुझे नहीं समझा। गित्सु लकारेषु, गित्सु लकारेषु, डित्सु नहीं है, ग है, गकार। गो है जो क्या? हाँ, जिसमें ओके, गकार की संज्ञा हुई है, लंग हाँ लकार है, लिंग लकार है, लुंग हाँ लकार है, सभी। हाँ, ओके ओके, मेरा तस गलती। थस थ मिप, उसको क्या आदेश होता है? उसको ताम ताम ता Tam तो ताम ताम तम तो तम tam ta. तो त, हाँ, और मिप को मिप्रा Am. अम हो गया। हाँ। 9 प्रत्यय सिद्ध हो गए हम लोग के। अवगच्छन्ति वा सर्वे एतावत् पर्यन्तं? कापि शंका अस्ति लंग लकारे? नास्ति महोदय। सर, एक प्रश्न पूछूं कि ये प्रत्यय का कौन सा सेशन चल रहा है, फर्स्ट सेकंड थर्ड प्रत्यय आपके का द्वारा? ये पहला मैंने लट लकार करवाया था, फिर लंग लकार करवाया था। ये अच्छा, लंग लकार की प्रैक्टिस हो रही है। ओके। सो उसका रिकॉर्डिंग है क्या, लट लकार? मेरा यूट्यूब में सभी है, सभी है। ओके, आपके नाम से वो सर्च करने की। आप महोदय, कुलम ग्रुप में हैं? अत्र तस्तस्तामिपां तां तं तामः अस्ति। तस् तस् and ta mip
नित्यं गित् सूत्रेण दट् सकारस्य सूत्रेण लोपः भवति। तां तं त अम् अस्ति विसर्गं कुत्र भवति महोदय? विसर्ग तामः कुत्र अस्ति? विसर्ग तो नास्ति कुत्र अत्र। तां तं तामः इति सूत्रं खलु? तान् तं तामः प्रथमा विभक्ति, दिस् इस् अ सूत्रम। नौ तस्थस्थमिपां, दिस् इस् षष्ठी बहुवचने, तेषां स्थाने तस् तान् तं तामः इति आदेशः कृतः। सो प्रथमा बहुवचन तान् तं तामः। अस्तु महोदय। हानि रामः, निमित्तम् आदेशः। हाँ, तस्थस्थमिपां स्थाने अयम् आदेशः, तां तं त अम्। दिस् इस् अ समास, समस्तपदम्। अस्तु अस्तु महोदय, अवगतम्। अस्तु, कार्तिक महोदय अवगच्छति वा? कार्तिक महोदय। I think Mahodaya. I think his skin. Frozen, I think. क्रमरूपेण तां तां त अम् आगच्छति। क्रमेण तस्थस्थ मिप् एतेषां प्रत्ययानां स्थानेन क्रमेण तां तं त अम् इति आगच्छति। परस्मैपदी लङ्लकारे तर्हि अस्माकं प्रत्ययः सिद्धः अभवन्। इदानीं यदा सकारः अत्र अस्ति, अत्र केवलं सकार, सकारस्य कृते एकं द्रष्टव्यं, यदा अजन्तः अङ्गः अस्ति अच् परे, तस्य ससजुषोरुः इत्यनेन रुत्व भूत्वा विसर्गः भवति, अभवः इति। परन्तु यदा हलन्त अस्ति, अङ्ग यदा हलन्त अस्ति, तर्हि किं भवति? सकारस्य लोपः भवति। सकारस्य लोपः भवति। हल्यङ्गाभ्यो दीर्घश्रुति अपृक्त हल् इति सूत्रेण दीर्घ अभ्याभ्यो श्रुति स अपृक्त हल् सूति एक मिनिट एकवारं पुनः वदतु। एक निमिषम्। हल्यङ्गाभ्यो दीर्घात् हलि गिम्प तथा there are three conditions here. One is the hali. Then gimp pratyaya, stri gimp pratyaya dirgha ikaranta shabda, and dirgha akaranta shabda, yada lata shabda, rama shabda, and then the nadi shabda. Yada tasmat anantaram su pratyaya, prasama vibhakti su pratyaya, तथा ती या लकारे अस्ति चेत् ती तथा सी प्रत्यय आगच्छति, तथा तस्य लोपः भवति। यदा वयं पश्यामः लता अधिकं सु, तर्हि सु इत्यनेन यदा वयम् इत्संज्ञां कुर्मः केवलं सकार एव अवशिष्यते। अत्र तस्मात् पूर्वम् आकारः अस्ति खलु, लता इत्यस्मिन् आकारः विद्यते अन्ते, तस्मात् परं सकारः अस्ति। अयं सकारः कस्य सकारः? सु इत्यस्य प्रत्ययः सकारः। सो three pratyayas get loped. Okay? Su pratyaya prathama vibhakti and T and C of the lat lakar or the lang lakar in the T and C. मध्यम पुरुषस्य सी सकारः लोप भवति। I'll come to that. So if it is an hal pratyaya, if it is an ajanta anga, then it will be visarga. But if it is not a halanta, like abhinat, भिद धातु अस्ति, तत्र लङ् लकारे अभिनत् अथवा अभिनत् इति रूपं भवति इति। एक निमिषम् अनम्यूट कार्तिकेय महोदय, प्लीज कैन यू म्यूट योरसेल्फ? या आई हैव डन दैट। सो यदा वयम् अभिनत् कुर्मः, अत्र भिद धातु अस्ति, भिद धातु अस्ति,
तत्र अकार अभिनद अथवा अभिनत इति रूपद्वयं भवति। तस्मात् अनन्तरं सकारः आगच्छति। तर्हि एतस्य सूत्रेण एतेन सूत्रेण तस्य सकारस्य लोपः भवति। अभिनत इति एव अवशिष्यते। And I'm writing the sutra here. लिखितमासीत्। अत्र पश्यतु, परस्मैपदेषु मध्यमपुरुषस्य सप्रत्ययः यदा अचः इत्युक्ते अजन्तस्य अङ्गस्य परे भवति तदा ससजुषोरु तथा खरवसानयोः विसर्जनीयः इत्यतयोः सूत्रयोः विसर्गः भवति। अजन्तस्य अङ्गस्य परे यदा अङ्गस्य अन्ते कोऽपि अच् वर्णः भवति तदा तस्य विसर्गः भवति ऋत्व भूत्वा। परन्तु यदा हलन्त अस्ति तर्हि किं भवति? हलन्त धातु कुत्र भवितुम् अर्हति? कुत्र भवितुम् अर्हति? यदा अदादिगणे अस्ति, जुहोत्यादिगणे अस्ति। तस्मात् अनन्तरं कोऽपि विकरणप्रत्ययः नास्ति। तर्हि अत्र अभिनत इति भिद् धातुः अभिनत इति प्रत्यय रूपम् आगच्छति। धातु व्हाट शुड आई से, अंग भवति। तस्मात् अनन्तरं यदा सकारः आगच्छति मध्यमपुरुषस्य प्रथम एकवचने तर्हि तस्य सकारस्य लोपः भवति। दिस इज द सूत्रम। हल्यङ्गाभ्यो दीर्घात् सुतिस्य पृक्तं हल। हलि ङिप् आप। देयर आर थ्री कंडीशन। हल परे अथवा दीर्घ इकारांत, दीर्घात एंड आकारांत परे यदा सु प्रत्ययः अथवा ति अथवा सी प्रत्यय आगच्छति तस्य लोपः भवति। ओके, अवगच्छन्ति वा? आम् महोदय। आमामाम्। Thus you have to just remember this sutra. अजन्त अस्ति चेत् हलन्त्याम् विसर्गः भवति, हलन्त अस्ति चेत् लोपः भवति। हाँ, ओके। अतः सुतिस्य पृक्तम् इति लिखितम् अस्ति। सुतिसि अपृक्तम्। अपृक्तम् इति जानाति वा सर्वे? संज्ञा नहीं मालूम। क्यों नहीं मालूम? अपृक्तम्। मनसि नास्ति खलु? अपृक्त एकार प्रत्ययस्य, अपृक्त एकाल प्रत्ययः। यदा प्रत्यय में एक ही अच रहेगा, एक प्रत्यय में एक ही वर्ण रहेगा अल, तो उसको अपृक्त संज्ञा होती है। एक ही वर्ण। अत्र यदा सकारः अस्ति, सी अस्ति, तस्य इकारस्य लोपो भूत्वा केवलं सकार एव भवति। अत्र तकार अपि भवति, तकार अपि अस्ति, एकमेव वर्ण अस्ति, तस्यापि लोपो भवति। यदा इदमेव सूत्रेण हल्लङ्ग्याभ्यो दीर्घात् सुति सपृक्त्य हल इति सूत्रेण तकारस्य सकारस्य अपि लोपो भवति in the lang lakare when it is a halant anga. So that is why it is given in bracket visarga and sakara. Okay.
The sakara will convert it to visarga if it is followed by an ajanta anga. Ajanta anga. Astu Mahoday. But if the anga is halanta, then the sakara is totally omitted. Understood now? This is the special of this Mahoday. Madhyam Purusha Sakara. महोदय पुनः एकवारं कृपया वदतु महोदय. Are you sharing it? I think I am, isn't it? Am I not sharing? No. What you Yeah, said No. just now about that you are not. I'm. It is showing that I'm sharing it. नहीं नहीं. It is visible, sir. It is visible. It's visible. Visible only, Sutram Mahodaya. about These this got lopah is visible. You said some other sutram now, no? That what is meant by This is Asti. halyangyabhyo dirghat sutis sapruktam hal. This is the sutra. apruktam? You were explaining for pruktam, no? Apruktam. That was Apruktam. I've taught you in the aprukta sangya in the first classes, second classes, I think. Okay, I'll see. Aprukta. Aprukta means ekal. Only one al is there. After by deletion or by omission of any prakriya, if only one al is left, so there are chances of it getting deleted. In this case, aprukta hal, atra hali, then nyap, then ap, akaranta, dirgha ikaranta, and hali, pare. Tari yada su ityukte prathama vibhakti supratyaya तथा लट लकार लकार प्रत्यय तिंग प्रत्ययस्य तिप तथा सिप प्रत्यय आगच्छति तस्य स्थाने लोपो भवति. Avagatam, Mahodaya. Mahodaya, apruptam means is only one al, right? Only one al. Apruptam, right? Okay. Only one al. Pratyayasya al. Okay. Understood, everyone? Padmavati Bhagini, Shanka अस्ति वा? No, Mahodaya, I am going back to recollect the sannyas because I was not there. So, aprukta means what Mahodaya, we, apruktam it is is a hal sign- or raj, Aprukta ekaksharam. ekakshara. Eka al means it can be either ach or a vyanjana. Achar, yes. Al. Only one letter is left. Mahodaya, aprupta is a sanya, Mahodaya. It is It's a sanya. It's called aprukta. Okay, धन्यवाद. यस्मिन् प्रत्यये केवलम् एक एव वर्णः अस्ति सः अपृक्त इति नाम्ना ज्ञायते. प्रत्ययः, only pratyaya. Then we will have one more sutra after that where apruktasya vakarasya api lopo bhavati. यदा अप्रुक्त वकार भवति तस्य अपि लोपो भवति. यदा क्विप् प्रत्ययवदं वदामः, क्विप् प्रत्ययः अस्ति, ककार गच्छति, पकार गच्छति, इकार गच्छति, वकार एव अवशिष्यते, तस्यापि लोपो भवति. वेर अप्रुक्तस्य इति सूत्रेण. अस्तु. इदानीम् आत्मनेपदी प्रत्ययानां तिङ्सिद्धि. त इताम् अन्त, थाः इथां ध्वम्, इवहिमहि. Okay? So, ta, atam, jha, thas, atham, dhvam, it, vahi, mahi. Now, from there is no change in the ta. It stays as it is. Now, atam will convert to itam. You know the sutra. Am Mahodaya. वदतु कथम् आगच्छति? आतोङ्गितः इति सूत्रेण इ इति भवति. And then लोपव्योर्वलि इति सूत्रेण यकारः लोपः भवति, इ एव अवशिष्यति. इदम् उत्तमं. सर्वे अवगच्छन्ति वा? Does everyone understand now what Satyaji has told?
आतोङ्गित इति सूत्रमस्ति ङित्सु लकारेषु। तर्हि अत्र आताम् इति अस्ति। आस्थाने माइण्ड् हा आस्थाने इय इतम्। आदेशः भवति। हम्म। तर्हि इयताम् इति भवति। अनेन यकारस्य लोपो भवति। लोपो व्योर्वलि इति सूत्रेण। Why it has not been made टीतः आत्मने पदानां टेरे इते केन कारणेन नास्ति अत्र? अदन्त मैथिली अङ्ग भगिनी अस्ति। मैथिली अदन्त। भगिनी मैथिली भगिनी वदतु। अदन्त अङ्ग अस्ति। नो No. No, इते केन कारणेन न भवत्? ite. Because of you telling no that val pratyaya, because of Val the val. pratyahar no. Val pratyahar is something different. Okay, Here. I'm lost. No, every time you cannot get lost. We have to find you now. Okay. I'll have to go through everything again, Mahodaya. I have to write it down. Then I think I will remember. I have to write step by step. Atam, then how it happens, and then the derivation I have to write it down. only. So now what the other person said that itam, it comes because of the nityangitah atongitah sutrena. Tari atam, a will convert it to iya, then lopo vyo vali, then itam comes, and itham will come in the madhyam purush. But why tam and why not te? लकारः नास्ति। तित् लकारे तित् प्रत्ययः अस्ति महोदय। टीत आत्मने पदानां टेरे तित्सु लकारेषु एव अयम् आदेशः। ङित्सु Okay. लकारेषु एव आदेशः नास्ति। Oh, Git is accepted as with, but the sutra is not. You are confusing between Git and Pit. What I am telling about the tit lakareshu means lot lakara, lit lakara, lut lakara, whatever. These are called tit lakara, ending with a takara. Yasmin takaratsya sanya jata. So in that case, tita atmane padanam tere ityasya prasaktihi asti. परंतु यत्र ङित् लकारः अस्ति तस्य इदं सूत्रस्य अस्य सूत्रस्य प्रसक्तिः एव नास्ति, because it is not a tit lakara, so tit atmane padanam tere doesn't come. Okay, only for the tit lakare that atmane. Okay, that sutram is applicable. If there is no tit, that's not applicable. Understood? Idanim avagatam. Manasi likha Because somehow I'm getting a bit confused also nowadays. I have to sort it out in my head. Shamyata Mahodaya. Samartha, please help her. Yes. So now za, what will the adesha? अन्तः झोन्तः Taha. Because it's ja, then it's Anta. the tasya lopaha, that ta also will go. What about thasa? Sakarasya lopaha. Yes. न Katham lopah bhavati? No. That's ruhu. It gets Rutva visargo. Kada agachati? When you are giving a reply, please try to say it is not happening to the pratyaya, right? It is happening to the pratyaya, the padam, padante. Don't say thasasya sakarasya lopo bhavati. No. When it is converted to a padam, then padanta sakar, ante yada sakarasi, tasya rutva bhavati. Ramas iti padam asti, tasya ramas tatra sakarasya rutva bhavati. केवलं स इति पदं सु इति अस्ति तस्य ऋत्व न भवति। ससजुषोरुः कुत्र कार्यं करोति? पदान्ते सकारस्य। So thas will stay as it is, but when it is combined with a dhatu, like it will say vanda, then avanda thas. Let the first rupam will be avanda thas. Then the sakara will be converted to rutva and then finally visarga. So avandathaha iti rupam. Because it happens padante. Padante.
Similarly, Ramah plus su. Rama plus su, prasama vibhakti. Sasajushoro, first step is Ramas. Ramas and then Ramaru, then Ramaha. We cannot just convert just because Rama is there. We just cannot say Sa to Ru and Ru to Visarga and then add Visarga to the Rama. It is not the step. Okay? Thasa will stay Thas as it is. Thaha. Thasa ultimately will be converted to Thasa in the Padanta. Okay? Understood, everyone? आम् महोदय अत्रापि इथाम एव भवति आतोंगित इति सूत्रेण. So if the adantanga is not there, what will be the rupa? Now we are doing atongita is a adantanga. Yada tasmat purvam yadi anga adanta asti. Yada anadantanga asti tari kim bhavati? Unmute bhutva vadatu Maithili Bhagini. If it's anadanta anga, then it combines directly with the lakara pratyas. Ihi bhavati. No. Thas will stay that itam and antam, itam and itham, it will not be converted to akara, will not be converted to iya. Because it is atongitaha. Accordingly, if it is not an adantanga and the anadantanga, it will stay as atam and itam, atam and atham. So anadantanga yada pratyayah bhavanti tari ta atam antam अथवा ta atam atam एवं भवति. ta atam ant at एवं भवति. We will come to the anadantanga separately in the, but I am just giving you the hint what will be happening. If it is an adantanga following a thas pratyaya, then sasajusho ruhu bhavati, and or the atam and itam, atam will be converted to itam and atham will be converted to itham for the adantanga. But if the anga is not adanta, then that factor is not applying. The sutra does not apply at all. It remains So the it will same. same as it is. Idanim dhvam. There is no change in the dhvam. Okay. No adesha krita atra. Trapi kutrapi adesha nasti kevalam it sanya I vahi mahi. So in the Atmanepadi, there is nothing much to do except changing from itam and itham. Understood, everyone? आम् महोदय लङ्लकारेषु कापि प्रत्यादेशेषु सन्ति कस्य शङ्का अस्ति वा? न महोदय क्लियर् महोदय क्लियर् महोदय तर्हि वयम् अद्य लोट् लकारस्य प्रारम्भं कुर्मः. The first thing the sutra comes is loto langvat. Lot lakarah langvat eva bhavati iti Paninina uktam. And that is the reason I have first taken lang lakara after lat lakara, so that you are familiar with the sutram. Lot lakar is a special lakar which combines the characteristics of both tit lakar as well as nit lakar. Okay. There are some sutras will take from the
tit lakara, and some sutras will take from the git lakara. Okay. What is the sutra name? Lot lung with the Loto langvat. Loto langvat. महोदय अहं प्रयासं करवाणि लोट्लकारस्य हाँ करोतु. तत्रैव मम सन्देहः आसीत् किल अतः अस्तु. तिप् तिप्तस्थि तिप्तस्था मिप्पस्मस् एक मूलरूपाणि हम लिखामि अनेन अनन्तरं भवती वदतु. आम् इदानीं वदतु. महोदय प्रथमम् अहं लोटो लङ्घ्वत् किल अतः तस्तस्तमिपां तान्तां तमः इति तस्तमिपाम् आदौ तस्थस्थमिपां तान्तं तामः इति सूत्रस्य प्रसक्तिः अत्र अस्ति. तर्हि तस्य स्थाने तां थस्थाने तं थ इत्यस्य स्थाने ता and mip इत्यस्य मिप् स्थाने अन्य आदेशः भवति. अन्य आदेशः वदामि महोदय. तत्रैव मम सन्देहः आसीत् किल. इत्यस्य स्थाने मेर्निः इत्यस्य अनेन सूत्रेण प इत्यस्य हलन्त्यं सूत्रेण संज्ञा भवति. मी स्थाने नि आदेशः भवति. अनन्तरं वस् वस् मिस् वस्मस् अत्र महोदय पाठ वस्मस् नित्यङ्गितः वाम उत्तमपुरुषे आडुत्तमस्य पिच् आ दीर्घाकारः इत्यपि अङ्गकार्ये भवति. पठानि आनि आव आम आडुत्तमस्य पिच् आगच्छति महोदय. पिच्च आगच्छति. अनन्तरं सिप् सिप् इत्यस्य शून्यता एरुः इति सूत्रम्. एरुः तिप् तिप् इत्यस्य महोदय तिप सिप तिप् हलन्तं सूत्रेण संज्ञा भवति. प्लस् इ एरुः इत्यनेन सूत्रेण लोट् लकारे इकारस्य स्थाने एरुः सूत्रवशात् उकारः आदेशः भवति. तु भवति. झि झोन्तः सूत्र अनन्तरम् एरुः. अत्र एकवचने अङ्क्यरूपम् अपि भवति. तद् कथं भवति? तात् इति तु तात् तामन्तु. I'll come. That is दीर्घसूत्र. I don't know. I'll come. तात् बहु दीर्घम् अस्ति. सिप् सिप् पकारस्य लोपः भवति हलन्त्यं. महोदय तत्रापि शून्यः कथम्? I'll come to it. Whatever you start, you do. Continue. There are two roops here, right? You told 5 or 6 sutras. Teharyapicca इति न अत्र सि इत्यस्य हि आदेशः भवति. हि इत्यस्य लोपः अपि भवति. अनन्तरं let us first now tip sip and mip are pit pratyayas, right? Because pratyaya pakarasya संज्ञा भवति. परन्तु अत्र लोट लकारे अत्र we don't want pit pratyaya in the madhyam purush ekvachanam. So what Panini has done,
There he apit cha. So he pratyaya will be apit pratyaya. There he apit cha, it is apit pratyaya. He will be apit. So first T is apit, C is apit. C के स्थान पे जो ही आया वो अपित. अस्तु. अनन्तरं एक अत्र आड् उत्तमस्य पिच्, आड् उत्तमस्य पिच् तर्हि मिप् इति आगच्छति. मिप् तो पूर्वमेव पित् प्रत्ययः आसीत्, परन्तु वस् मस् अपित् प्रत्ययाः सन्ति. इदानीम् आड् उत्तमस्य पिच् इत्यनेन ते अपि पित् प्रत्ययः भवति. अत्र आड् उत्तमस्य पिच् इति परस्मैपदेषु अपि भवति, आत्मनेपदेषु अपि भवति. So he has not specified which pada to be made this ad uttamasya picha. So it just said uttama purushe. So parasmay padeshu api bhavati, atmane padeshu api bhavati. आत्मनेपति मध्ये वृद्धि भवति महोदय उत्तमपुरुषस्य. So एतावत् पर्यन्तं कस्य शङ्का अस्ति? Any particular person who has not मध्यमपुरुष एकवचनम् एकवारं वदतु महोदय. दीप इत्यस्य सी पकारस्य लोपः भवति, तस्मात् सी इति भवति खलु. इदानीं सेहरि अपिच्च इति सूत्रमस्ति. सी को ही आदेश होता है और जो ही है वो अपित होता है. अस्तु. Sir, I have not understood the conversion. Ti to eruhu and eru to huti. तो व्हाट इज एरुहु मतलब क्या है? ए है. इकार की षष्ठी विभक्ति ए है. ए है उहु. आप ऐसे सोचिए, आप ए है उहु. ए है षष्ठी ऑफ ई. जैसे हरि शब्द है, हरि प्रथमा विभक्ति हरि, षष्ठी विभक्ति हरे है. तादृशमेव ई ए है. ए है रु, उसको उहु आदेश हुआ. ए है उहु, उसको जब आप विसर्ग संधि से आप करने गए तो उसको ए रुहु आ गया. ए है उहु, प्रथमा विभक्ति उहु, गुरुहु शब्द, गुरु शब्द उहु, गुरु प्रथमा एक वचन है. ए है उहु, तो ए रुहु सूत्र आ गया. इसमें क्या होगा देखिए, ए है और रूहु है, सॉरी उहु है. यहाँ जो विसर्ग है उसके जगह पर उसका रेफादेश हो गया ए रूहु. समझ में आ रहा? ये इसमें भी होगा, इसमें भी होगा. से को अंतिमे झोंत में भी होगा. अंति के जगह पर अंतु होगा. ठीक है. अब सेहरी अपिच्च करके सूत्र जो आया वो ही आदेश करता है. तत्र किं सूत्रं महोदय? उकारः भवति खलु, तत्र किं सूत्रम् अस्ति? एरुहु. एरुहु. ओके. लोट लकारस्य प्रत्यय सिद्धः. अत्र एरुहु 3486 इति सूत्र संख्या 3486. then तस्थस्थमिपान्तान्तं तामः. 4 pratyayas are covered. 34101. लोटो लंगवत 3485 सूत्रम. एतावत् पर्यन्तम् अवगतं वा? पाणिनि मम एकः प्रश्नः अस्ति.
यथा लोटो लङ्वत् इति पाणिनिना उक्तं तर्हि तस्य नामेव लोङ् कर्तुं शक्नोति खलु। लोट् किमर्थं कृतं, लोङ् अपि कर्तुं शक्नोति। यदा लङ्वति एव कर्तुम् इच्छति सः, Then लोङ् एव कर्तुं शक्नोति। how will you differentiate when you are talking, whether you are talking about past tense or whether it's agya? How will you differentiate? No, it's a name. I can make it Oh, give it it's a a name. name, long. Then confusion will be. Why? Long and lung both can be made. It's not because of confusion, because he wanted to use the one sutra of Tita Atmane Padanam Tere. So he wanted to use the sutra also, Tita Atmane Padanam Tere. So Atmane Padeshu Atra Ekara Agachati. लोटी मी स्थाने आदेश मेर्नी इति सूत्रम भवत्या उक्तम। उत्तम पुरुषे आड् आगमः, आड् उत्तमस्य पिच्च। उत्तम पुरुषे परस्मैपदेषु अथवा आत्मनेपदेषु यदा प्रत्ययाः भवन्ति तस्मात् आट् इति आगमः भवति। ये सर्वे प्रत्ययाः पित् प्रत्ययाः भवन्ति। We have only tip, sip and mip pratyaya as pit pratyaya, and in the Uttam Purusha only mip pratyaya as a pit pratyaya. In the Atmane pratyaya ta atam jha thas atam dvam it vahi mahing etasmin kopi pratyaya pit nasti. परंतु अनेन सूत्रेण पाणिनिना किं कृतम् आड् उत्तमस्य पिच्च इति सूत्रेण उत्तम पुरुषस्य लोट् लकारेषु उत्तम पुरुषस्य सर्वे प्रत्ययाः पित् प्रत्ययाः कृताः। All pratyayas of the Uttam Purusha, whether it is Parasmaipadi or Atmanepadi, have been made pit pratyayas. It's like telling an adesha that you have to. परस्मैपदी मध्ये already पित् प्रत्यय अस्ति उत्तमपुरुष एकवचनं मध्ये, and एकमेव other अस्ति। two and आत्मनेपदी 3 Three. उत्तमपुरुष प्रत्यय मध्ये that sutra will apply. हाँ, आड् उत्तमस्य पिच्च। So एतावत् पर्यन्तं. Yesterday Padmavati Bhagini asked this doubt, Mahodaya. Sir, art Uttamasya picture is applicable to this all this in Uttama Purusha? Yeah. Yes? It's a lot lakare. Lot lakare. Okay, lot lakare. Only for lot lakare. That is why ani ava ama I avahai ama. Only for lot lakare they will be declined as pipit pratyas. Okay. So in the vasmas pratyeshu nityangita ityanena sakarasya lopah. The verb ma iti avashishyate, then add akarasya agamah ava ama. So etavat avagachanti udaharanena maya darshitam atra. I'll go through it again, Mahodaya, because Panini Maharishi has done a turncoat. So I have to pit has become a pit and then. No, see, just lot lakar has been told to act like the pratyayas of the lot lakar has been said that they are akin to lang lakara, loto langvat. But he hasn't made all the pratyayas as a lang lakar pratyaya. He wanted to keep the tita atmane padanam tere in the atmane padeshu pratyayas. These things you are looking just because you are looking the parasmaipadi pratyayas. When you are taking the atmanepadi pratyaya, then you can see what is the difference. How will it affects the pratyaya adesha. So prasmaipadeshu kapi shanka asti va? Na Mahodaya. This doubt we arised in Abhyasa class मध्ये अपि भवति मध्ये पित् प्रत्यय नास्ति, किमर्थम् आनि आवा आम इति पित् प्रत्यय इति वक्तुं शक्यते इति क्वश्चन्
we raised that doubt, Mahodaya. इदानीम् अङ्ग महोदय अदन्तम् पुनः अस्ति एकवारं वक्तुं पुनः शक्नोति वा? Yes. किं वक्तव्यं मया? आनि आव आम आड् उत्तमस्य पिच्च आट् उत्तमस्य पिच् आट् इति आगमः टकार आट् सो यस्मात् आदिष्टः भवति तस्य पूर्वमेव तस्य स्थानं भवति सो प्रत्यये अत्र आदिष्टः अस्ति विधीयते प्रत्ययानां विधीयते सो तस्मात् पूर्वमेव आकारस्य स्थापनं भवति सो अत्र किम् अस्माभिः कृतं मेर् नि इति सूत्रमे आदौ वयं नि इति मिप् स्थाने नि इति स्थापितम् वस्मस् इत्यतयोः सकारस्य लोपः भवति नित्यङ्गितः इत्यनेन then this va and ma are apit pratyayas because there is no pakara and now the coined a sutra ad uttamasya picha uttam purushasya sarveshu pratyayeshu akarasya agamah Oh, सर्वेषु प्रत्ययेषु so ni ani ava ama and ai avahi amahi tatta sarvatra eva ai akara drishyate. oh, that's why Ami, even everywhere, even in the Ani ava Lat- ama everywhere, lat. not let only in lot lot. lot So this sutram is applicable only to Angutam. lot lakar. Lot lakar. Okay, so art comes. So okay, patani, patava, patama. Okay, I'll go through it again, Mahodaya, and then I'll write it. What I have understood, I will tell you, sir. This MIP was mas. So MIP sutram mairni sutra and karnena me to get converted to ni, and then adung angut aduttamasya picha. Aduttamasya picha. Aduttamasya picha sutra and karnena ni purum art agachati art ta it lopah bhavati ani. It becomes ani. Similarly, was becomes va. That before that it becomes since aduntamasya picha sutrena Art. No, break it. So it will be easier for you to pronounce. Art uttamasya picha. Art uttamasya pitcha. Now, whatever the sutra, there is all sandhis here. Okay. So it will be difficult. So you have to first to understand, you break down the sandhis. Okay. Art uttamasya pitcha. Pitcha. Okay. Okay. So this is how you break. Okay. Art. Oh, okay. Art uttamasya pitcha. Right. Right, sir. It's not art, but it's art. Okay. Art. Yes. Art uttamasya pitcha. So this is a sutram. Yes. So uttam purushasya षड् प्रत्ययाः सन्ति तेषां सर्वेषाम् आकारस्य आगमः भवति आनि आव आम इति परस्मैपदेषु अस्माभिः दृष्टम्. Now there is one sutra comes to for the lopa of the he. When the anga is adanta, then he gets lopa. Ato he he iti sutram. Ato he he. Ato he he. This is the sutram 64105. अतो अत के बाद में अत मतलब पंचमी विभक्ति है ह्रस्व अकार
अंग यदि अदंत अंग है, उसके बाद में यदि ही प्रत्यय आता है तो ही का लोप हो जाता है अथवा लुक हो जाता है। तो अभव अभव होता है, परंतु यदि अनदंत अंग है तो क्या अभव नहीं, भव सिर्फ रहता है। अभव तो लंग लकार में चला गया, अभव नहीं भव। हम लोग भव भवतात करते हैं ना, तो भव। लेकिन जब अनदंत अंग है तो उसमें शक्नु ही होता है, शक्नु नहीं आता है, शक्नु ही। उसमें अनदंत अंग में ही का लोप नहीं होता। अतो हे इति सूत्रम। नाउ जो तात वाला जो है उसके लिए एक सूत्र कॉइन किया हुआ है, तुह्यो तास्तंग आशिष्यान तरस्याम, तुह्यो तातंग आशिष्यन्न तरस्याम। तू और ही के जगह पर, अब देखिए सी के जगह पर नहीं कहा है, तू और ही के जगह पर तातंग आदेश होगा आशीषी के रूप में, आशीष के रूप में। यदि किसी को आदेश देना है तो हम लोट लकार का यूज करते हैं ना, तो परंतु आशीष करना है, किसी को आशीर्वाद देना है वो नहीं, परंतु मन से जो अच्छा हो कि भाई तुम्हारा धनवान है, तुमको विद्या मिले, जो भी मिले, तो आशीष के अर्थ में ही तात का प्रयोग होता है। तो तातंग का आदेश होता है, और तातंग कैसा है? गीत। गीत है तो अपित हो गया। सो तू प्रत्यय है, पित है, तात है, अपित है। समझ में आ रहा है? आम देखिए महोदय। यहाँ पर तू है, तात है। Oh, that is why in pratyaya we say tip, sip, mip, sa, ta, tu, ta, sa. हाँ, शून्य तात। So this is the एक वचन है, तू तात, ही तात, he will get lopa in the adanta anga. So I am writing all three, ठीक है? He, अवगच्छन्ति वा? But in Juhodya Gana, isn't it, Mahodaya? Dehi, that he is used there. हाँ, but this is not anadantanga, right? They are doing is adantanga. Adantanga, then there is a lopa. अनदंतांगे तो भवति एव, शक्नु ही अपि अस्ति। So now tatang is tu, it comes from the tip, so it is a pit. Tat comes from tatang, git asti, anena pit. He ser hi apitcha, apit pratyaya. Tatang api apit pratyaya. Ani iti prit pratyaya. समर्थ छाया जी, आपको समझ में आ रहा है? हाँ महोदय। डाउट होगा तो पूछिएगा आप। Sir, one question, sir. All these things, only they are all prit pratyana, sir. Two, that is what I have written here. What is the original pratyaya? Tip, sip and mip pratyayas in the ekvachanam. Correct, sir. Tip, sip and mip, all are pit pratyayas. Correct, sir. But in the lot lakar, that is changing. So when we are doing a tu pratyaya in the pratham purush ekvachanam, so ti के स्थान पर eru से tu करिए आपने, tu हो गया. Correct. So but it is come in the sthana of the tip. So it is a pit pratyaya. Sthanivat adeshaha.
सो Okay. स्थान में जो भी आदेश होता है वो स्थानी के हिसाब से ही बिहेव करता है. Correct. तो तु स्थाने टिप् स्थाने तु आदेश. सो स अपि पित् भवति. Correct. परंतु मध्यम पुरुष एकवचन किम् अस्ति? सी स्थाने हि आदेश कृत परंतु पुनः कृत अपि च इति. सेर् हि अपि च. Okay. तो से के स्थान में सी के स्थान में ही आदेश हुआ, वो अपित हो गया. और Correct, sir. तातंग है तो अपित ही है, गीत है बोल करके. Okay. Okay. तात इज बेसिकली तातंग. अत्र तातंग. गीत नकारस्य इति संज्ञा जाता अनेन गीत प्रत्यय. गीत प्रत्यय अस्ति अनेन अपित प्रत्यय. And only I have one confused, sir, because in the, only here, only in particular lot, tu and tat both are existing. Yes, two different, Okay. but Yes. have a specific meaning where tat is used only in the case of ashishi, not in the Ashi, case okay. of nimantran, amantran, adesha, vidhi. No, only in case of ashishi tat can be used. Okay. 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 It is specifically says tu iho tatang ashishya anantar anyatarasyam. Tu hi tatang ashishi anyatarasyam. Okay, sir. आशीषी. Right. तू और ही के स्थान पर आएगा, सी के स्थान पर नहीं बोला है, ही के स्थान पर. सी के स्थान में आप बोलेंगे तो फिर से बोलेंगे तो सी के तो पित्त था, तो फिर ये हमारा तातंग आ गया, तो उसको भी पित्त होना चाहिए. तो उसके पहले ही कर दिया उसको, तो ही अपित प्रत्यय ही है. उसके स्थान पर फिर गीत उसको तातंग किया, तो उसके साथ में उसका कोई चेंज नहीं हुआ. How this sunya has come, sir? Sunyam. शून्य मीन्स नथिंग. Okay. Okay. लोप. Lopa. Correct. Lopa. Okay. Lopa. Right. In case of adantanga, that he gets loped, so it is 0. If it is anadantanga, the he stays as it is. So shaknu hi, dehi, rupan dehi, jayan dehi. It's like that. And in case of Ashirwad, you can use tat also. And ani, by default, ani, ava, ama, ai, avahi, amahi are pit pratyas by adesha. Padmavati Bhagini? आं महोदय. शङ्का रूपं देहि हि इत्यस्य रूपं देहि अवगम्यते. तत्र यदि तात् आगच्छति तर्हि देहि इत्यस्य कथं रूपं भवति? देयतात् इति भवेत् कदाचित्. देतात्, देहि देतात्. अस्तु महोदय, धन्यवादः. तत्र देङ् रक्षणे इति अस्ति खलु. दात्तात् अस्ति. It's not आम्, देतात्, आम्. दात्तात्. दात्तात्. Because it is anadant, it is an what's it, apit pratyaya, so we cannot have a guna. So we cannot have a. Da will stay da. So datat. Datat and dehi. दातात. दादाने दाने न तो दा रक्षणे अस्ति. दा रक्षणे. अस्तु महोदय. दाने अपि भवति. सेमि अस्ति. तो दातात्. तत्र मध्यमतकारस्य द्वित्वं न भवति किल? दातात्. अत्र दा धातु अस्ति, अस्य तो ज्योत्यादिगणे अस्ति, तर्हि द्वित्वं तो भवति खलु. Then one sutra also comes nabhyasthayoratah. So antima आकारस्य लोपः भवति, ह्रस्वः भवति. दादा अस्ति चेत् दाद भवति. Then dada and tata.
So when kharicha, datta, tat, dattat. Shall I write down? Avgamyate, but if you can write kharicha ityanena sutrena dat tat dat. This is a dhatu. There is a dhatu is a dha. Okay, da. So then the sutram comes. We are making a jhotyadi asti. Abhya doubling dvitvam bhavati. Da da. Then shnabhyastayor atah iti sutrena dada. Akaranta angasya hrasva bhavati. And then is a tata. एतावत् पर्यन्तम् अवगम्यते वा? आं महोदय। खरिच इत्यनेन दकारस्य तकारः भवति। तात्। खरिच दातात और तात् जलाम जशवन्ते। जलाम जशवन्ते तकारस्य दीर्घमपि आवश्यकं। मध्यमवर्णस्य जस्त्वं भवति। जस्त्वं भवति। तत्र जस्त्वं भवति। तात् तकारस्य दीर्घं। दात्तात्। आं महोदय। धन्यवादः महोदय। तर्हि परस्मैपदेषु सर्वे अवगन्तुं शक्नुवन्ति वा? आं महोदय। इदानीम् आत्मनेपदेषु वयं गच्छामः। प्रत्ययः वदन्तु। त आतां ज तास् आतां द्वम् ईट् वहिमहि। त आतां च थास् आतां ध्वम् इट् वहि महि। इदानीम् अत्र कथम् आगच्छति वदतु। तो वैसा भी रहेगा। सबसे पहले लोट लकार में क्या करना है आपको? सबसे पहले उसको आपको लट लकार का रूट आपको बनाना है। सबसे पहले उसको लट लकार बनाना है। लट लकार आत्मनेपदी प्रत्ययः योजयन्तु। तर्हि अत्र रूपाणि किं भवति? ते इते अन्ते। ते इते अन्ते। अन्ते। थे इथे इथे द्वे। ए वहे वहे महे। महे। So first we have made the tita atmanepadanam tere इत्यनेन तस्य टी भागस्य एकारं कृतम्। ए आदेशः कृतः। Now the first sutra comes in is आमेतः। आम एतः। So जहां पर एकार है उसको आम आदेश करना है। एकार है उसको आम आदेश करना है। आमेतः इति सूत्रम। आमेतः ये सूत्र है। आमेतः। क्या बोलता है सूत्र? ताम एतः। क्या हो रहा है? तर्हि अत्र त अस्ति। त अधिकम आम ताम अत्र आताम अस्ति। तत्र ईताम कृतम खलु? ईताम ईताम अन्ताम।
अन्ताम् अन्ताम् इदानीम् एतावत् पर्यन्तं we have special thing is atham, itham. इथाम् So we are not touching dve. A will have again we tam will have no am here is not there. I That is have. for there up etavat parintam alam. So tam, itam, antam, and itham. Now then here also there are two different sutras that will kick in. The first is the ametah. By we change this to tam, itam. Ta will change to tam. Atam will change to itam. Jha will change to antam. Okay. Now the one more sutra comes here for the thas or the and dve. The and dve. Savabhyam vamau. This is sutram name is Savabhyam vamau. What does it do? Sakara, madhyam purush sakara and vakare pare ye ekara asti. ठासस से उसको हम लोग ने यहाँ पर किया. सकारे परे तथा वकारे परे अत्र तस्य वकार आदेश भवति अरे मकार आदेश भवति. सो यहाँ पर क्या है? स और ए. ठीक है. उसको जगह एकार के जगह पर हम लोग ने वकार आदेश किया. तो स और व स्व. और यहाँ पर जो द्वे है ए, इसके जगह पर हम लोग ने ध्वम ध्वम एकार को अम आदेश किया. एकार को यहाँ आम only on you top told Mahodaya, एकार but को here- वकारस्य आदेशः यहाँ मकारस्य आदेशः. हाँ, मकारस्य आदेश. एकार को मकार किया. महोदय अत्र एकारको रस्व अम् इति भवति, आम् इति न वा? किम् उक्तम्? द्वम् अस्ति खलु, तत्र एकारः अस्ति, द्व अधिकम् ए अस्ति, एकारस्य स्थाने अम् एव आगच्छति वा? अम् इति आदेशः भवति. रस्वम् अम् आदेशः भवति. अम्. ओके. तो ध्व अस्ति, ध्व अस्ति, तस्य एक निमिषं टङ्कण दोषः मया कृतः. ध्व तस्य अम् आदेशः भवति. आम् इति भवति फर्स्ट वन. Which one? फर्स्ट त मध्ये आम् इति भवति दीर्घम्, अत्र रस्वं भवति. ताम् इताम् अन्ताम् she's talking about. So I have done the tam itam antam. I have written tam itam antam here. No महोदय, in first सूत्र मध्ये दीर्घं भवति, अत्र रस्वं भवति इति मम प्रश्नः. ताम् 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 तकार आकारः. Okay. So am adesha we are doing am adesha. We are not doing adesha. So ta, rasva, takar and am. So tam. Ametah sutra. This is the Ametah sutra. Ekarasya किं करोति इदं सूत्रम्? एकारस्य स्थाने आम् आदेशः करोति. यत्र यत्र एकार विद्यते तस्य आम् इत्यनेन परिवर्तनं भवति. That is my question महोदय. अत्र अपि एकारः अस्ति, तत्र तत् सूत्रं नास्ति वा इति मम प्रश्नः. बाधते. So this is the Ametah सूत्रस्य exception. Okay. बाधक सूत्र. So in the se and dve, savabhyam vamo, it is the badhak sutra of Ametah. अवगतं महोदय. So se Mahoday Kshamyatam, this is you mean this Swabhyam Vamo is Badhaka Sutra of Ametah? Ametah. So what this Swabhyam Vamo? सवाभ्याम स के बाद में यदि एकार है और व के बाद में एकार है तो उसको रिस्पेक्टिवली वकार और अम आदेश होगा.
Okay, sir. Got it, sir. Atra sa, sorry, sa and a in the Madhyam Purusha, and dhva and a. Swo dhom. Dhva and a. अस्तु तस्य एकारस्य अम् इति भवति। हाँ अत्र वकार भवति, Swo. Swa. अत्र अम् इति भवति। It is clear, Mahodaya, now. Yes. हाँ तो It is this will clear. be swa and dhvam. Understood? Swa and dhvam. अत्र सूत्रं महोदय वा अति सूत्रं Savabhyam vamau. सवाभ्यां वाम। Savabhyam vamau. So this is the sutra sankhya 3491. Savabhyam vamau. सकारात् परस्य एकारस्य व आदेश तथा वकारात् परस्य एकारस्य अम आदेश भवति। Is because in the chart it is because swabhyam, sir. In the chart, this sutra. If you see this chart, this one, this chart. Left side. No, yeah, left side chart, load chart. See the sutra, it is written as swabhyam. Savabhyam it is lekha. Savabhyam. Sir, here it is swabhyam, sir. But in the chart, the sutra chart. Okay. That is, yeah. Savabhyam vamau. I will check again if there is any mistake. Not Savabhyam here, vamau sir. Here, Searching for that Savabhyam Sutram, I couldn't find it in the chart. That's why I was waiting. No. In the chart here, sir, in the chart here, you will find that sutram is. Okay. It is mentioned as swabhyam, sir. Okay. But it is Savabhyam vamau. Yes, sir. I got confused there. Yeah. 3491. 3491. Yes, sir. So सकरे परे एकारस्य व आदेश तथा वकारे परे एकारस्य अम आदेश. So that happens to those the C or se will become converted to swa and dhve will be converted to dhvam. Okay? एतावत् पर्यन्तम् अवगतं वा? आं महोदय। So now the last. Now the sutra comes eta ai. Eta ai. There is A, you have to put I. हाँ eta ai. So यत्र एकार दृश्यते तस्य स्थाने ऐ इति भवति. अत्र ईकार अस्ति, अत्र एकारः कृतः टित् आत्मनेपदानां टेरे, तस्य स्थाने ऐकार आगच्छति. I, Vahai, Mahai. हाँ तत्रापि वहै आगच्छति. वहै. हे भगवान. महि. Avahi. So how And this ad conversion uttamasi. is taking place, sir? Vahai becomes Vahai. Vahai becomes Vahai. How this conversion is? Can you So this is sutram eta e. Eta ai. This is the sutra. Eta ai. Kutra, sir? Nadrisite. This is the right hand side I have written. Okay. Okay, I am looking the left side. Okay. This is the sutra. Eta ai 3493. Yeah, got it, sir. Got it. प्रथम उत्तम पुरुषस्य प्रत्ययेषु विद्यमानस्य एकारस्य ऐकार आदेशः. सो ईकारस्य ए भवति आदौ, एकारस्य ऐ. That is why it is said eta ai.
Then ad uttamasya picha, again avahi, amahai, avahai, amahai. Oh, okay. The last two also same एतस्थाने ऐ इति भवति. A and I. Okay. This is a vahai, a mahai. Etasmin kapi shanka nasti. There is one sutra here, which is a vidhi sutra of the vriddhi sandhi. Atascha. Atascha. यदा आकार आगम भवति कुत्रापि तस्मात् परं वृद्धि भवति. आपरे नौ सी अत्र ऐकार अस्ति, आ इति अस्ति, तस्मात् परं ऐकार अस्ति. सो वृद्धि. अजादि अस्ति चेत् वृद्धि, हलादि अस्ति चेत् गुण इति भवति वा महोदय? When I have said गुण भवति. हलादि अस्ति तो कथा भी कथं भवति, गुण कथा आगच्छति. स्वर अस्ति तर्हि अपि तो वृद्धि भवति खलु, अथवा गुण भवति. आम् आम् महोदय. So a and I will together make a vruddhi. So I. So atascha iti sutram. I have not written here maybe. But you told Which one? एत इति ऐ इति भवति इति. हाँ, that's eta I iti sutram. एकारस्य ऐ आदेश भवति. There is उत्तम पुरुषस्य एकारस्य ऐ आदेश भवति. So ए वहे महे, लट् लकारे पुरुषकी अस्ति ए वहे महे, तस्य स्थाने ऐ वहै महै. Okay, okay. And उत्तम पुरुषस्य द्विवचनम् and बहुवचनं मध्ये वहै महै. आटश्च इति सूत्रं भवति. उत्तम पुरुषे एकवचने अपि आटश्च आगच्छति खलु. तयोः मध्ये वृद्धि भवति. वृद्धिसन्धि भूत्वा एकमेव आदेश एकादेश भवति. Okay महोदय. We will do this thing when we will do the vruddhi sandhi. Subbalakshmi Bhagini has raised her hand. I don't know why. Subbalakshmi Bhagini wants to say something. पूर्वं भवता किं धातुः स्वीकृतं, तत्र दात्तात् इति रूपम् आगतं खलु. तत्र धातुः किं महोदय? दाणे धातु. तर्हि जुहोत्यादिगणः धातुः वा? अभ्यस्त. अनेन द्वित्वं कृतम्. आम्, द्वित्वं कृतं, किन्तु दा विषये ह्रस्वः अपि भवति खलु, दकारः एव तिष्ठति खलु. प्रथमदा विषये दात्तात् न भवति खलु, दत्तात् इति भवति खलु. एकनिमिषं द्रष्टव्यम्. तत्र द्वित्वविषये प्रथमवर्णस्य ह्रस्वः भवति इति. ददा इति भवति. द्वितीयदकारः भवता उक्तं श्नाभ्यस्तयोरातः. अनादिशेषः सूत्रेण अभ्यासस्य ह्रस्वः भवति. अभ्यास अनादिशेषः इति सूत्रेण दा इति भवति.
आम् दत्तात् एव भवति भगिनी, मया लिखितं किञ्चित् टङ्कणं दोषः अस्ति, दत्तात् एव भवेत्। अस्तु, धन्यवादः। धन्यवादः हा, महोदय। तद्ददा एव भवति, हलादिशेष इत्यनेन ददा इति भवति। अस्तु, अन्य कोऽपि प्रश्नः? Sir, in the Uttama Purusha, that is the it is getting converted to the Latlakare A, that A is Eta A Sutrana Karanena, it becomes Eta I. Eta I. Eta I Sutrana, it becomes I. I. Then Mahai. Wahai. Wahai and Mahi. It becomes At Uttamasya Picha Sutrana Karanena A iti agachati. And A plus A, it becomes then A plus A is equal to A. I. So let us just go through the Sutrani. For the lot lakara atmanevadi pratyayanam Sutrani. First, Ametah. What is the steps? First, you have to convert Su to the lat lakar pratyaya. Te ite ante, se ite dve, evahe mahe. Then apply this Ametah. यत्र अत्र एकारः अस्ति तत्र तत्र आम इति लिखितव्यम्। द्वितीयः स्थाने न भवति परन्तु सर्वत्र एव भवति। अत्र त अस्ति, ते इति लटि भवति, तस्मात् आम इति आदेशः कृतः, तर्हि एकारस्य ताम आदेशः, तर्हि आता ते इत्युक्ते ताम भवति। आते आतोङ्गित सूत्रेण इते, देन् एकारस्य आमेत इति सूत्रेण इताम। झोन्त सूत्रेण अन्त अकार अन्ते तित आत्मनेपदानां टेरे इत्यनेन अन्ते आगच्छति। अनेन एकारस्य आमादेश अन्ताम। ताम इताम अन्ताम। Okay, then we took the second step, सवाभ्याम वामौ, सवाभ्याम वामौ। से थासस्य स्थाने से आगच्छति, द्वे तस्य स्थाने सकारस्य परे यदा एकार अस्ति, एकारस्य स्थाने वकारादेशः, तथा द्वे इत्यस्य वकारे परे एकार अस्ति, तस्य स्थाने अमादेशः। तर्हि स्व एंड ध्वम। देन एत ऐ, उत्तम पुरुषे एत ऐ, यत्र यत्र उत्तम पुरुषे एकार वर्तते तस्य स्थाने ऐकार आदिष्ट। अस्तु, तर्हि इत् अत्र अस्ति, इत् स्थाने टकारस्य संज्ञा भवति, ईकारस्य स्थाने एकार भवति, एकारस्य स्थाने ऐकार भवति। तादृशमेव वहे इति अस्ति, एकारस्य स्थाने वहै, महे अस्ति महै। आड् उत्तमस्य पिच्छ इति सूत्रेण आकारस्य आगमः।
तर्हि पुनश्च आटश्च इति सूत्रेण वृद्धि भवति। आ प्लस ऐ वृद्धि, ऐ आवहै आमहै। So this is the pratyayah tam itam antam swa itham dhvam ai avahai amahai. प्रश्नः? मैथिली भगिनी वक्तुं शक्नोति वा? The last that vruddhi, I'm not clear, sir. Here, see the. We are doing a vruddhi adesha anayoh sthane. Kutra, So, sir? Kutra? see, just see on the right hand side. Here it is a. First is the it asti khalu atra. Yes, it, sir. Yes. ईट अस्ति तस्य स्थाने इकार टकारस्य इत् संज्ञा जाता इ इति अवशिष्यते. Correct, sir. So first we did was टित आत्मने पदानां टेरे. Correct. So इकारस्य स्थाने एकारः आगच्छति. Right. इदानीम् एत ऐ इति सूत्रेण एकारस्य ऐकारः भवति. Correct, sir. So ऐ. Right. Now आड् उत्तमस्य पिच्च इति सूत्रेण आकारस्य आगमः. Correct, sir. So आ प्लस ऐ. केवलम् उत्तम So A plus I will remain I only. हाँ, वृद्धि आदेश अनयोः स्थाने वृद्धि आदेश भवति ऐ. Right. आवहै आमहै. And वहै महै which एत ऐ सूत्रेण वहै महै भवति. परंतु he is confused about why I. What has happened to A? So A plus I will become a वृद्धि संज्ञक and I will be stand. उभयोः स्थाने वृद्धि आदेश. उभयोः स्थाने. महोदय अत्र अपि प्रथमपुरुष द्विवचनम् and मध्यमपुरुष द्विवचन मध्ये लोपव्योर्वलि सूत्रम् अपि भवति खलु महोदय? इ इति भवति, अनन्तरं लोपः भवति, अदन्त अंगेषु भवति. Okay. Sir, I got confused because A plus, because Mahai is getting converted to Mahai. A getting added. A plus Mahai, it becomes Amahai. So there is no vruddhi here. Amahai is getting added, right? Because A is followed by Hal, Vyanjana. So there is no vruddhi sanghi. So vruddhi happens between Swara. Where Swar Sandhi. Correct. But here A plus I comes. So I is an agent shabd, agent varna, H varna. Correct. So definitely it will have a vruddhi adesha. Correct. But see, in A plus I, because still it is remaining as I only. So yeah, vruddhi bhavati, vruddhi adesha, atascha iti sutram. Atascha. Atascha. Okay. Only that is happening. Vruddhi sutram is only applied to only the Uttama Purusha ekavachanam. Ekavachane. Right. Mahodaya, Satya Bhagini was telling about the Vyorbali. Can you explain that in this context? This is an itam and antam. Iyate and iyathe. First we did because it's an adantanga and then followed by atam and itam. Atam and atham. So the atham akara will be converted to iya. So iya ityasmin yakarasya lopo vyorvali iti sutrena yakarasya lopa. So itam, ite and ithe. First you say ite and ithe. Now ekarasya ameta iti sutrena amadesha. So itam and itham. Ametaha sutrena. So what will be the first step? First make lat lakar pratyaya and then convert to the lot lakar. Otherwise it will be confusing. In the Atmanepadi. Otherwise it will be confusing because in the say there is no thas. If the here we say savabhyam vamo, so there is no direct relation to thas because it is giving to sa swa direct te and dve. It is thasas se, we have converted to thasas se. So now the pratyay is se. And so se ityasya ekarasya sthane vakaradesha. थास से हम लोग थासस से सूत्र से में कन्वर्ट किया
और से में जो एकार है उसको सवाभ्याम वामो, इस सूत्र से हम लोग ने उसको स्व बनाया, एकार को हटा करके वकार बैठाया, सवाभ्याम वामो। और ध्वे जो था उसमें से एकार के जगह पर हम आदेश किया, तो ध्वम। So that means what we understood was in Atmanepada Rupam, first must write the letter Rupams and then apply the Sutrams on the letter Rupams आमेतः, and to get lot Rupams. हाँ, Great. first the lat lakara you have to convert to lat lakara, then Yes. apply the sutram ametah, then savabhyam vamau eta ai, Yes. Yes. and aduttamasya pitcha, Yes. and atascha. Artist. Yes, sir. Yes. धन्यवाद महोदय। अस्तु, एतावत्पर्यन्तं शङ्का अस्ति वा इदानीम्? It's clear to me. क्लियर् महोदय। अस्तु, अग्रिमवर्गे